सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमणम् इति तं प्रणमाम्यहम्। येनान्तश्चकृतो विश्वे सर्वेषां जीविनां परो कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततो अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्।